हरि ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचान् अवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवचोद्ध्वातात् अवदक्षिणातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मया त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयैलेमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवाः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीताः त्वं कालत्रयातीताः त्वं मूलाधारासितोऽसि नित्यं त्वं शक्तित्रयात्मकाः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूस्वरो गणादिपूर्वमुच्चाय वर्णादि तदनन्तरम् अनुस्वारपरतराः अर्धेन्द्रुलसितं तारेण रुद्धम् एतत्तमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धिः सैषा गणेशविद्या गणकृषिः निःसृद्गायत्रीछन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टान्ते प्रकृते पुरुषात् परम् एवं ध्यायेति यो नित्यं स योगी योगिनावराः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। एतत् अथर्वशीर्षयोदिते स ब्रह्मभूयाय कल्पते स सर्वथा सुखममेदते स सर्वविघ्नैः न बाधते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवसकृतं पापं नाशयति सायं प्रातो प्रयुजानो अपापो भवति सर्वत्र धियानो अपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षं शिष्याय न देयं यो योधि मोहादास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत अनेन गणपति अभिषिञ्चति स वाङ्मी भवति चतुर्थ्यामन्नचरण जपति स विद्यावान् भवति स मेधावान् भवति इत्यर्थवर्णवाक्यं ब्रह्मद्यावर्णं विद्यात् न भिदेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वैष्णवोपवो भवति यो लार्जयति स यशोवान् भवति स मेधावान् भवति स मोदकसहस्रेण यजति
स वाञ्छितफलं वाप्नोति यसाज्य सम्यर्दिजयति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्या प्रतिभासन्निधो वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एयं वेदम् उच्युपनिषद। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनाविधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति।